षट्पञ्चाशं दशकं 56 कालीय अनुग्रहः। रुचिरकम्पितकुण्डलमण्डलः सुचिरमीशननर्थितपन्नगे अमरताडितदुन्दुभिसुन्दरं वियति गायति दैवतयौवते। नमति यद्यदमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतं परिमथन् पदपङ्करुहाचिरं व्यहरताः करतालमनोहरम्। त्वदवभग्नविभुग्नफणागणे गलितशोणितशोणितपाथसि फणिपतावसीदति सन्नताः तदबलास्तव माधवपादयोः। अयि पुरैव चिराय परिश्रुत त्वदनुभावविलीनहृदोहिताः मुनिभिरप्यनवाप्यपथैस्तवैः नुनुवुरीश भवन्तमयन्त्रितम्। फणिवधूगणभक्तिविलोकन प्रविकसत्करुणाकुलचेतसा फणिपथेद्भवताच्युतजीवितः त्वयि समर्पितमूर्तिरवानमत्। रमणकं व्रजवारिधिमध्यगं फणिरिपूर्णकरोति विरोधिताम् इति भवद्वचनान्यतिमानयन् फणिपतिर्निरगादुरगैः समम्। फणिवधूजनदत्तमणिव्रज ज्वलितहारदुकूलविभूषितः तटगतैः प्रमदाश्रुविमिश्रितैः समगता स्वजनैर्दिवसावधौ। निशि पुनस्तमसा व्रजमन्दिरं व्रजितुमक्षमयेव जनोत्करे स्वपिति तत्र भवच्चरणाश्रये दवकृशानुररुन्धसमन्ततः। प्रभुदितान्नथ पालय पालयेति उदयधार्तरवान् पशुपालकान् अवितुमाशु पपाथ महानलं किमिह चित्रमयं खलु ते मुखम्। शिखिनिवर्णत एव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मे गदान्। ॐ श्री हरये नमः। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन् नमस्ते।